नमः अंतःसरदे भूते शुभायां विश्वमूर्तयः त्वं यज्ञस्वं वशिकारस्वं इंद्रस्वं रुद्रस्वं विष्णुस्वं ब्रह्मत्वं प्रजापतिः त्वं तदावः भोज्योतिरसोमृतं ब्रह्मभूर्भुवस्वर अधैतं विष्णवे चरन्निर्भवति यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठते श्रोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठाये स्वायते नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वाग्देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नो वाणी प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मादिवद्ब्रह्मादिवद्ब्रह्मा शिवो मे अस्तु सदा शिवो श्रीगौरीश्वरपूजा भवादेव्यै नमः वेदोक्त दिव्यस्वर्णमन्त्रपुष्पाक्षतां समर्पयामि प्रदक्षिणं कृत्वा